वेङ्कटेश ईशा शेषाद्रिशिखरवासा शेषाद्रिशिखरवासा श्रीवेङ्कटेश ईशा शेषाद्रिशिखरवासा। यक्ष्मामावस्तेन ईशतमाघशघुं सौरुद्रस्य हेतिः परिवो वृणक्तभ्रुवो अस्मिन् गोपतौ स्यात् बह्वीर्यजमानस्य पशून् पाहि हरिः ओम् अग्नायाहि वेते वृणानो वेदाते निहोता सच्चिबर्षि हरिः ओम् चिन्नो देवीरभीष्टय आपो भवन्तु पेते शंयोरभिस्रवन्तु नः हरिः ओम् ओमित्यग्रे व्याहरेत् नमैति पश्चात् नारायणायैत्य पृष्ठात् ओमित्यैकाक्षरं नमैति द्व्यक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणाष्टाक्षरपदम्